अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। नेपालदेशे प्रधानमन्त्रिणः ओली इत्येतस्य त्यागपत्रप्रदानानन्तरम् अपि नैव अवसिता हिंसा। संसत्समीत्य अनेकानि भवनानि दग्धानि। सेनाप्रमुखस्य आह्वानं हिंसां परित्यज्य संवादं समाचरन्तु प्रदर्शनकारिणः। तावत् जेन् ज़ी इत्येतस्य वंशक्रमस्य बृहत्तमा मन्त्रणा अद्य। प्रतिवेशि देशे नेपाले जायमानां स्थितिमालक्ष्य प्रधानमन्त्री नरेन्द्र मोदी चिन्तां प्रकटितवान्। उक्तवान् यत् नेपालदेशे स्थिरता भारताय आवश्यकी। तावत् उत्तरप्रदेशोत्तराखण्ड दिल्ली प्रदेशेषु सुरक्षा व्यवस्था सुदृढा। कतर देशस्य राजधान्याम् इस्राएल देशस्य बृहत्तमम् आक्रमणम्। हमास समूहस्य नेतारः तत्र आक्रमणे अभिचिह्निताः। प्रधानमन्त्री नेतन्याहु इत्यसौ स्वीकृतवान् आक्रमणस्य उत्तरदायित्वम्। नवनिर्वाचिताय उपराष्ट्रपतये सीपी राधाकृष्णन् इत्येतस्मै शुभकामना सन्देशान् प्रदातुं जनानां क्रमः सततम् अनुवर्तमानः। प्रधानमन्त्री नरेन्द्र मोदी कृतवान् मेलनम्। तावत् क्रीडावार्तायाम् एशिया कप T20 टूर्नामेंट प्रतियोगितायाम् अद्य भारतीयं दलं कुर्यात् स्वाभियानस्य शुभारम्भम्। प्रथमे द्वन्द्वे भवेत् यूएई इत्येतेन समं संघर्षः। इदानीं वार्ताः विस्तरेण। नेपालदेशे यूनां प्रशासनविरोधि प्रदर्शनं हिंसकरूपं प्राप्नोति। नेपालदेशस्य प्रधानमन्त्री केपी शर्मा ओली इत्येषः देशे जायमानं प्रशासनविरोधि प्रदर्शनमभिलक्ष्य गतदिने स्वपदात् त्यागपत्रं प्रदत्तवान्। तत्रैव प्रदर्शनकारिणः राष्ट्रपतिं रामचन्द्रपौडेलं समेत्य अनेकेषां शीर्षनेतॄणाम् आवासे आक्रमणं कृतवन्तः। संसद्भवने अपि हिंसाचारं दुरापादितवन्तः। सूचनानुसारं प्रदर्शनावधौ 22 जनाः मृताः, प्रायः 500 जनाः च व्रणिताः जाताः। तावत् हिंसकप्रदर्शनम् आलक्ष्य नेपालप्रशासनेन सोमवासरे सामाजिकसञ्जालपटलेषु प्रवर्तितः प्रतिबन्धः अपाकृतः। अवधेयं यत् नेपालदेशे साम्प्रतं यावत् गृहमन्त्रिणं समेत्य 3 मन्त्रिणः स्वपदेभ्यः त्यागपत्रं प्रदत्तवन्तः। एतन्मध्ये नेपालदेशस्य सेनाप्रमुखः जनरल अशोक राज सिग्डेल इत्येषः देशनाम्ना स्वीयं सम्बोधनं प्रकाशितवान्। असौ उक्तवान् यत् प्रदर्शनकारिणः विरुध्य कठोरकार्याचरणं करिष्यते। सहैव असौ प्रदर्शनकारिणः संवादमार्गम् आश्रयितुं समाहूतवान्। तावत् जेन् ज़ी इत्येतस्य वंशक्रमस्य बृहत्तमा मन्त्रणा तत्र अद्य समाचरिता स्यात्। तत्रैव नेपालदेशे स्थितेन भारतीयदूतावासेन तत्र निवसद्भ्यः भारतीयनागरिकेभ्यः परामर्शः प्रकाशितः अस्ति। तेषां सहायतार्थं दूरभाषसम्पर्कसङ्ख्या अपि प्रकाशितङ्गता अस्ति। नेपालदेशे जातानि प्रतिकूलानि राजनीतिकपरिवर्तनानि अभिलक्ष्य उत्तराखण्डराज्यस्य मुख्यमन्त्री पुष्करसिंहधामी इत्येषः अन्ताराष्ट्रियसीमाभिः संयुक्ते सुरक्षाविषये आरक्षकाणाम् अथ प्राशासनिकाधिकारिणाम् उपवेशनं समाहूतवान्। एतदुपवेशनं दृश्यश्रव्यपरान्तर्जालीयमाध्यमेन समायोजितं गतम्। एतस्मिन् उपवेशने सुरक्षास्थितिः गहनतया समीक्षिता। तावत् मुख्यमन्त्री तान् अधिकारिणः निर्दिष्टवान् यत् तैः भारतप्रशासनपक्षतः सुरक्षागताः दिङ्निर्देशाः अनुपालनीयाः इति। नवनिर्वाचिताय उपराष्ट्रपतये सीपी राधाकृष्णन् इत्येतस्मै शुभकामना सन्देशान् प्रदातुं जनानां क्रमः सततम् अनुवर्तमानः अस्ति। तावत् उपराष्ट्रपतिपदाय समाचरिते निर्वाचने विजयं प्राप्तवान् राष्ट्रियजनतान्त्रिकसंयुतेः प्रत्याशिः सीपी राधाकृष्णन् इत्येषः द्वितीय सर्वोच्चसंवैधानिकपदाय स्वीयनिर्वाचनं राष्ट्रवादिविचारधारायाः जयत्वेन प्रतिपादितवान्।
असौ उक्तवान् यत् 47-अधिक-2000तमं वर्षं यावत् विकसितभारतस्य निर्माणं करणीयमस्ति। निर्वाचनावसानानन्तरम् अस्माभिः देशस्य विकासमुद्दिश्य कार्यं कर्तव्यं भविष्यति। असौ लोकतन्त्रे शासनपक्षस्य विपक्षस्य च उभयोः योगदानं महत्त्वपूर्णं प्रतिपादितवान्। We should not do politics in everything. We have to forget, once the election is over, we have to forget the politics and we have to concentrate on the development. In the new capacity, I will try my best for the development of this nation. In democracy, ruling party as well as opposition, both are important. It is the two sides of the same coin. The interest of the democracy will be taken into account. Every post is important, but every post has its own limitations. We have to understand that and we have to work within that framework. तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सीपी राधाकृष्णन् वर्याय उपराष्ट्रपतिपतित्वेन निर्वाचनानन्तरं तस्मै शुभकामनाः प्रदत्तवती। राष्ट्रपतिवर्यया एक्स इत्यत्र प्रकाशिते स्वीये सन्देशे लिखितं यत् सीपी राधाकृष्णन् इत्येषः उपराष्ट्रपतिपतित्वेन चितः जातः, तस्मै वर्धापनानि। सार्वजनिकजीवने दशकेभ्यः समृद्धानुभवाः भवतः राष्ट्रस्य प्रगतौ महत्त्वपूर्णं योगदानं प्रदास्यन्ते। भवतः सफलप्रभावशाली कार्यकालाय शुभकामनाः। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी देशस्य नूतनोपराष्ट्रपतिपदासीनया सीपी राधाकृष्णन् इत्येतेन समं नवदिल्ल्यां मिलितवान्। उपराष्ट्रपतिपदनिर्वाचने सीपी राधाकृष्णन् वर्यस्य विजयपरायाः घोषणायाः अनन्तरं प्रधानमन्त्री नवनिर्वाचिताय उपराष्ट्रपतये शुभकामनाः प्रदत्तवान्। प्रधानमन्त्री नरेन्द्र मोदी हिमाचलप्रदेशे जलप्लवनेन प्रभावितानां क्षेत्राणां वायवीयं सर्वेक्षणं गतदिने विहितवान्। तदनु प्रधानमन्त्री आपद्दुष्प्रभावितैः पीडितैः समं संवादं समाचरितवान्, तेषां च स्वास्थ्यसम्बद्धादिकं विषयकं पृष्टवान्। तावत् कांगडानगरे सञ्जाते समीक्षोपवेशने प्रधानमन्त्रिणे स्थितेः विषये विस्तृताः सूचनाः प्रदत्तं गताः। अत्र क्रमे प्रधानमन्त्री हिमाचलप्रदेशराज्याय 1500-कोटिसमन्वितानां रूप्यकाणां वित्तीयसहायतां समुद्घुष्टवान्। एतेन साकमेव राज्यापत्मोचनबलस्य अथ प्रधानमन्त्री कृषकसम्माननिधियोजनायाः द्वितीयं देयराशिम् अग्रिमरूपेण प्रसारयिष्यते इत्यपि प्रधानमन्त्री तत्र सूचितवान्। अनुक्रमं तावत् प्रधानमन्त्री मृतकानां निकटवर्तिभ्यः परिजनेभ्यः द्विलक्षयुतानां रूप्यकाणाम् अथ च गम्भीररूपेण व्रणितेभ्यः जनेभ्यः 50,000 मूल्यानां राशेः अपि घोषणां कृतवान्। एतदतिरिच्य प्रधानमन्त्री आवास योजनायाः अन्तर्गतं तत्र क्षतिग्रस्तानां गृहाणां जियो टैगिंग इति भूस्थानिकी प्रक्रिया सुनिश्चिता जाता। अनया हि टैगिंग इत्यनया प्रक्रियया क्षतिग्रस्तानां गृहाणां समाकलनं तीव्रगत्या भवितुं शक्यते। अथ अनेन हि सममेव निर्बाधरूपेण शिक्षां सुनिश्चेतुं क्षतिग्रस्तविद्यालयानां प्रतिवेदनस्वीकरणप्रक्रिया सरला भविष्यति इति सूच्यते। तावत् समग्र शिक्षाभियानस्य अन्तर्गतं ससमयं सहायता प्रदास्यते इति। तावत् प्रधानमन्त्री नरेन्द्र मोदी पंजाब राज्यानि जलप्लव प्रभावितानां क्षेत्राणां वायवीयं सर्वेक्षणं कृत्वा तत्र स्थितिं समीक्षितवान्। एतदनु प्रधानमन्त्री नरेन्द्र मोदी गुरदासपुरे जलप्लवनेन दुष्प्रभावितान् पीडितजनान् मिलितवान्। पीडितानां च परिस्थितिं स्वास्थ्यं च पृष्टवान्। अत्र क्रमे प्रधानमन्त्री एतस्मै पंजाब राज्याय 1600-कोटिरूप्यकसमन्विताः वित्तीयसहायताः समुद्घोषितवान्। अयं राशिः तेषां 12,000-कोटिसमन्वितरूप्यकाणाम् अतिरिक्तमस्ति, यो हि पूर्वमेव राज्यस्य पार्श्वे निहितः अस्ति। एतदनन्तरं प्रधानमन्त्री नरेन्द्र मोदी दिवंगतानां परिजनेभ्यः 2,00,000-रूप्यकसमन्वितानां राशीनाम् अथ व्रणितेभ्यः 50,000 मूल्ययुतानां राशीनां सहायतां समुद्घोषितवान्। तावत् प्रधानमन्त्री गुरदासपुरे उच्चस्तरीयम् उपवेशनं कृत्वा जलप्लवनस्य स्थितिं समीक्षितवान्। अनेन सहैव प्रधानमन्त्री एतस्मिन् राज्ये साहाय्योद्धारकार्येषु संलग्नैः सैन्यबलानां सदस्यैः सह संवादमपि साधितवान्।
निर्वाचनायोगः अद्य एकम् उच्चस्तरीयम् उपवेशनं समायोजयति। एतस्मिन् उपवेशने मतदातॄणां सूचीनां SIR इत्येतस्य विशेषगहनपुनरीक्षणस्य राष्ट्रव्यापि क्रियान्वयनम् अभिलक्ष्य चर्चा सम्भाव्यते। सहैव अत्र उपवेशने SIR इत्येतस्यां प्रक्रियायां सम्भावितसमाह्वानेषु प्रविधिपरे सहायताविषये अथ जनजागरूकताभियानेषु अपि चर्चा भविष्यति इति अनुमीयमानम्। देशस्य सकलराज्यानां केन्द्रशासितप्रदेशानां मुख्याः निर्वाचनाधिकारिणः च अत्र उपवेशने सहभागितां समाचरेयुः। छत्तीसगढ़ राज्यस्य राजधान्यां रायपुरे मुख्यमन्त्रिणः विष्णुदेव सायस्य अध्यक्षतायां नक्सलोन्मूलनाभियानस्य संयुक्तस्य यूनिफाइड कमाण्ड इत्येतस्य उपवेशनं समायोजितं गतम्। तावत् एतस्मिन् उपवेशने नक्सल विरोधि सम्बद्धानाम् अभियानानां स्थितिम् अपि च तेषां प्रगतिं समीक्षिता जाता। अनेन हि साकमेव नक्सल प्रभावितेषु क्षेत्रेषु प्रचाल्यमानेषु विकासकार्येषु अपि विस्तृता चर्चा जाता। एतदुपवेशनम् आलक्ष्य छत्तीसगढ़ राज्यस्य मुख्यमन्त्री विष्णुदेव सायः सूचितवान् यत् नक्सलवादं विरुध्य विगतेषु 20 मासेषु सैनिकानाम् अद्वितीयायाः सफलतायाः अथ नियद नेल्ला नार योजनायाः माध्यमेन प्रशासकीययोजनानां प्रभावः प्रतिग्रामं जातः इति अवधातव्यम्। नक्सलवाद के साथ जो हमारे जवान लड़ रहे हैं और 20 महीने में अभूतपूर्व सफलता हासिल हुई है। क्षेत्र में नक्सलवाद तो समाप्त कर रहे हैं, लेकिन उनका विश्वास भी जीतना है, इसलिए विकास को पहुंचाना है उन तक, और उसके लिए नियत नेलानार योजना की शुरुआत किए हैं, जिसके माध्यम से सरकार की जो योजनाएं हैं उसको गांव तक पहुंचा पा रहे हैं। तो ये दोनों बिंदुओं पर बड़े विस्तार से सार्थक चर्चा हुई है। कतर देशस्य राजधान्याम् इस्राएल देशस्य सैनिकाः बृहत्तमम् आक्रमणं कृतवन्तः। अत्र आक्रमणे हमास समूहस्य 5 संख्याकाः नेतारः तत्र आक्रमणे मृत्युम् उपगताः। एतस्मिन् प्रकरणे तावत् प्रधानमन्त्री नेतन्याहू इत्यसौ आक्रमणस्य उत्तरदायित्वं स्वीकृतवान् अस्ति। क्रीडावार्तायाम् एशिया कप T20 टूर्नामेंट इत्येतस्यां प्रतियोगितायाम् अद्य भारतीयं दलं स्वाभियानस्य तत्र शुभारम्भं कुर्यात्। प्रथमे द्वन्द्वे संयुक्तारबामीरात दलेन समं सामुख्यं भवेत् भारतीयदलस्य। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।